प्रतिभा प्रभा प्रमुख सद्गुणैर्नियैः अतिविस्मयं नियमिनां मनोनयन् पुरुधी कदाचिदथ वेदनायकं विजनेशनैरुपससादतं वने सुविशेषशेषवदशेषवर्णित प्रतिबोद्धुरस्य ननु शिष्यतोचिता गुरुमानसस्य गुरुतापि सत्पतेः इति सोपसत्तिरमरैरमान्यत पुरयेव पूरितमपूरयत्पुनः ननु कृष्ण एष परमार्थसङ्ख्यया भगवन्मनः पुरमिवायतं पुरा निजधामतां च जगृहे तदद्भुतम् इतिहाससुन्दरपुराणसूत्रसत्प्रिय पञ्चरात्र निजभावसंयुतम् अशृणोदनन्त हृदनन्ततोचिरात् परमार्थमप्यगणितागमावलेः ऋजुपुङ्गवस्य परिजानतः स्वयं सकलं तदप्यलमनन्तजन्मसु स्वकृतोर्वनुग्रहबलादमुष्यतां विशिशेषशेषशयनः पुनर्धियम् अथ बादरायणसहायसम्पदा प्रययौ प्रणन्तुममितान्तरो युतः अपि नादिरायणपदोदितं हरेः वपुरन्तरं लसितमाश्रमान्तरे तमपश्यदाश्रमवरे प्रभूतधीः ज्वलनं ज्वलन्तमिव धूमवर्जितम् वरवल्कलाकलितमौञ्जिमेखलं विरसज्जटावलयमादिपूरुषम् अतिदुर्जयेन्द्रियजयादिरूपिणा तपसा वसन्तमिव सन्ततं वने निजरूपभूतनिरपेक्षनिर्मल प्रचुरात्मसौख्यरतमप्यनारतम् नयनद्वयेन नलिनप्रभामुषा परिफुल्लता विलसितेन विस्मयात् तमवेक्ष्य धर्मयमधर्मदुर्लभम् मनसेति भूरितरमानसो स्मरत् जगतां चतुर्दशतयं चतुर्मुखप्रमुखैर्युतं प्रलयमानिनाय यः तममुल्लसन्कमलयैव केवलं परमः स एष हि पुराणपूरुषः त्रिगुणाकृतिप्रकृतितो गुरुं ततः त्रिविधामहङ्कृतिममर्त्यखान्यतः अपि भूतपञ्चकमितोण्डमण्डलं भगवानसा विह जगन्ति चासृजत् विधिवायुवीन्द्रशिवकौशिकेशकान् अमरामरानुगनरासुरादिकान् सृजति प्रपालयति हन्ति सन्ततं स्वगतिं प्रयापयति चैष लीलया अगणय्यसद्गुणगणो विदूषणः स्ववशाखिलोऽप्यनुपचारतः स्वयं स्मृतिकीर्तनप्रणतिभिर्विमुक्तये स्वजनस्य यात्ययमनेकरूपताम् चतुराननाय चतुरः पुरागमान् प्रददावसावनिमिषेश्वरः प्रभुः विनिहत्य हि श्रुतिमुषं पुरातनं वपुषोद्धतं हयमुखेन सद्रिपुम् अमरेन्द्रवैरिभुजदण्डमण्डलप्रतिकर्षपुष्करपतद्धरोद्धृतिः विदधे वराह वपुषा मुनोर्मिमत्श्रुतिसिन्धुकच्छपतयाप्तरक्षिणा नरसिंह एष विददारदारुणम् प्रतिघोदये नखरचक्रतेजसा स्वरिपुंक्षणेन सरसस्फुरत्तनुं पृथुसत्त्वमिष्टजनभीतिभञ्जनः अपि वामनो ललितबाल्यवानयं प्रतिभाबलेन कृतदैत्यकौतुकः उपधेरधकृतबलीन्द्रशात्रवः स्वजनाय केवलमदात् परं पदम् कथयन्त्यमुं परशुभासमानगोहतमर्त्यदेवतमसं मुहुर्मुहुः जगतां हितं हरिमिवापरं हरिं गुरुशक्तितापसवरान्वयोद्भवम् करुणाकरः स वसुदेवमोददो भगवान् पुराहि मकरान्वये भवत् जितवान् दिशो दशरथोऽग्र्यसम्पदो जनको बभूव भुवि यस्य वैरिहा भुजगेश्वरोऽपि भुवनेश्वरप्रियः समजन्यथारिदरजन्म भुव्यभूत् तममुष्य कान्तिविजितेन्दुमग्रजं रमणीयमाहुरिह रामनामकं जनकेन सोऽथ विरहा सहिष्णुना मुहुरीक्षितो वनमनीयत प्रभुः चकितेन दुष्टजनतस्तपस्विना तत आसुरीं निशिचरीं जघानसः मुनिसप्ततन्तु कृतवैरबन्धनम् कटुकेश्यरिष्टपदमुख्यदुर्जनम् क्षपयन्तमुद्यत सुबाहुमाहवे तमथाभ्यनन्ददमरादिसद्गणः
सवने विकस्वर गुणस्वर द्विजे स्फुरिते चरन् सकल गोकुल प्रियः इतकामतापसरसार्द्रधीगिरः प्रतिलालयन् नरमतैश सुन्दरीः सहजान्वितः सकलमित्र संयुतो मथुरां पुरीं जनकवल्लभां गतः प्रविशन्निमां स जगदेकसुन्दरो नरनार्युदारनयनोत्सवो भवत् अथ खण्डितेश्वरधनुः सलीलया क्षपितोऽग्रसेन नृपपुत्रपौरुषः समुपास्य विप्रगुरुमव्यभूगुरुः स्वजनानमोदयदमेयतेजसा कमलामयं कमलपत्रलोचनां भुवमागतां नृपसुतां गृहीतवान् निजलीलया विजितराजशत्रवो मुदमापदाप्यपुरमब्धिदुर्गमम् स जगाममातृजनतुष्टये किल त्वरितो वनं विदधदीप्सितं सतां सह भार्ययापि शुभया महाजयध्वजलक्ष्मणाग्र्यसुहृदा विना मुदा समतीतपर्वतपुरोगदुर्गमः खरदूषणादिसुजनद्विषो बहून् स निहत्य विश्वभयदं सुदुःसहम् नरकं महातम उतानयत्क्रमात् रुचिराश्रमाजिरचिताग्र्यतेजसा प्रियया प्रियो भुवनमान्यया समं भृशमाकुलीकृतमदप्रमादवत् सुरपारिजातहृदवापधामसः हरितामधीशनरदेवमण्डलं दशकं विजित्य परभीषणं मुहुः स्फुरितामिह प्रियतमां निजश्रियम् भगवानुपैक्षत हरन्तमप्रियम् अभिनन्दितः पवननन्दनादिभिः स कदाचिदिन्द्रसुतवर्धको गवा निजराज्यमात्मदयिताय दत्तवान् हरिसूनवे हतविपक्षमुत्तमम् मुदमाप्य तत्र दयितोरुवार्तया मधुहामरुसुतमुखप्रवृत्तया हरितिग्मचक्रलसितोऽब्धिमध्यगम् प्रययौ स पुण्यजनसेवितं पुरम् पृथुकुम्भकर्णगजराजमुद्धतं ससहोदरं स विबुधेन्द्रशात्रवं धरणीभरं पृथुलचक्रमक्षिणोत् निशितेषु चक्रकृतविक्रमः प्रभुः अथ भार्यया हुतवहं प्रविष्टया सहितः सहोदरपुरःसरैरपि अयमाप्यधामचिरमिष्टदः सताम् निजमूलरूपपरमैक्यमेयिवान् महिदासपूज्यचरणो द्विजादभूत् विदितात् स विष्णुयशसोमलात्मनः इह यो दधे जगति पापशन्तये बहुधा महेति मतिदीप्तगोस्थितिम् सुतपोरुचेरयमपापकर्दमात् ननु मानवीतनयतामुपेयिवान् समयेन भूरि निजभक्तिपूरितान् समजीजनत्सु मनसः स देवराट् सुबृहत्पयोधरमिथ प्रसंहति प्रकटीभवत्परमयौवनाकृतिः असुराहिताम्बरविलासिनी तनुः प्रददावमुष्य सुरराशये सुधाम् सुजनाय दत्तपद आत्मशुद्धिदः सुकुमाररूप्य भवदेश शाश्वतः अनसूयया शुचिमनीषया धृतः परमादरेण मुनिपुङ्गवोढया दयितः सतां ऋषभ एष भूधरो वपुरुद्वहन् परमहंसलक्षणम् व्यहरद्वलक्षतमपक्षशोभनम् परतत्त्वलिप्सु सनकादिवन्दितः उदपादिधर्मतनयो ह्ययं हरिः नरदेवसोदर उदारविक्रमः अपि कृष्ण इत्यभिहितो मुदे सतां स्वयमेव यस्य सहजो व्यजायत परमात्मने सततमेकरूपिणे दशरूपिणे शतसहस्ररूपिणे अविकारिणे स्फुटमनन्तरूपिणे सुखचित्समस्ततनवे नमो नमः इति चिन्तयन्न विरळान्तरो हरिं प्रणनाम सप्रणयमादृतो मुना अजितौ परस्परसभाजितौ सतौ निकषा निषेदति पुरोपवेशिनौ विविधाविधाय किल तत्र सङ्कथाः वदनं मुनीन्द्रतनयस्य सुन्दरम् अवलोक्य लोकपतिरानतं महासुखतीर्थमाहरहसि स्म गामि माम् शृणु देव कार्यमवधार्य धैर्यवद्यदुदीर्यमाणमिदमार्यसम्मतम् भवितान्यदुष्करतरं विधाय तत् तरुणं तवावतरणं महाफलम्
अपिधाय सूत्रहृदयं सतां प्रियं प्रविधाय भाष्यमधुना निजेच्छया अपरैश्रुतिस्मृतिनिजार्थदूषकैः सुतरां तिरो भवति संविदाहता अपनेतुमेनमनयं कृतं खलैः प्रतिनेतुमात्मजनतां शुभां गतिं कुरु सूत्रभाष्यमविलम्बितं व्रजेः सुमतेन योजय कवे श्रुतिस्मृतीः अमितां मितामपि गिरं जगद्गुरोः इति तां निशम्य विरलेतरान्तरः वदतां वरस्तमवदत्तदातयोः विरहाक्षमः खलु चराचरेशयोः भवतोरितः सततसेवनामृते मम मङ्क्तुमस्तु भगवन्ननुग्रहः न लभेयवल्लभतमीदृशं सुखं जगतां त्रयेऽपि जगदेकमङ्गलम् कलिकालकालितगुणेधरातळे सुजनो ननूनमधुनास्ति योग्यधीः परतत्त्ववर्णनमयोग्यतावते ननु हव्यदानमिव निन्द्यते शुने इति तं ब्रुवाणमयमब्रवीद्विभुः भुवि सन्ति सौम्यपुरुषा गुणोचिताः विमलान्मणीनिव गुणोज्झितानि मान् दयया विशोधय विशुद्धगोगणैः तव कीर्तिरार्तिमतिमात्रमानयेत् अशुभान् प्रभाकर विभेव कौशिकान् कमलाकरानिव शुभान् प्रबोधयेत् परमाज्ञया मम विशेषतो निशम् इति सा महीधरमुखाद्विनिसृता जगतां सुखाय विशदा सरस्वती द्विजराजगो विषयतातिपूरितं प्रविवेशमध्वपृथुबुद्धिवारिधिं मतमित्यवेत्यमहितं महतोः अभिधाय बाढमिति धीरमतिः अनयोर्नियोगमधिरोपितवान् स्वशिरस्य नन्यसुवहं प्रणमन् आम्नायास्त्रय इव तत्त्वबोधकास्ते पापघ्नास्त्रय इव पावकाः प्रजानाम् लोका वा सकलभृतस्त्रयोऽत्र रेजुः सानन्दा मुनिसुतधर्मसूनुमध्वाः इति श्रीमत्कविकुलतिलकत्रिविक्रमपण्डिताचार्यसुत श्रीनारायणपण्डिताचार्यविरचिते श्रीमध्वविजये आनन्दाङ्किते अष्टमः सर्गः।